ಓಂ ಅಥ ಶ್ರೀ ಶುಕ್ಲಯಜುರ್ವೇದ ಕಾಣ್ವಶಾಖೀಯ సంహిత భాగమునందు పురుష సూక్త ప్రథమ మంత్రమునకు ఘనపాఠము ఇప్పుడు మనం విందాము. ఓం సహస్రశీర్షా పురుషః పురుషః సహస్రశీర్షా సహస్రశీర్షా పురుషః సహస్రాక్షః సహస్రాక్షః పురుషః సహస్రశీర్షా సహస్రశీర్షా పురుషః సహస్రాక్షః सहस्रशीर्षेति सहस्रशीर्षा पुरुषः सहस्राक्षः सहस्राक्षः पुरुषः पुरुषः सहस्राक्षः सहस्रपात् सहस्रपात् सहस्राक्षः पुरुषः पुरुषः सहस्राक्षः सहस्रपात् सहस्राक्षः सहस्रपात् सहस्रपात् सहस्राक्षः सहस्राक्षः सहस्रपात् सहस्राक्ष इति सहस्र अक्षः सहस्रपादिति सहस्रपात् सभूमिं भूमिग् सभूमिः सर्वतः सर्वतो भूमिग् सभूमिः सर्वताः भूमिः सर्वतः सर्वतो भूमिं भूमिः सर्वतः स्पृत्वा स्पृत्वा सर्वतो भूमिं भूमिः सर्वतः स्पृत्वा सर्वतः स्पृत्वा स्पृत्वा सर्वतः सर्वतः स्पृत्वात्यदि स्पृत्वा सर्वतः सर्वतः स्पृत्वाति स्पृत्वात्यदि स्पृत्वा स्पृत्वात्यदिष्ठदतिष्ठदति स्पृत्वा स्पृत्वात्यदिष्ठते अत्यदिष्ठदतिष्ठदत्यत्यदिष्ठद्दशाङ्गुलं दशाङ्गुलमतिष्ठदत्यत्यदिष्ठद्दशाङ्गुलम् अतिष्ठद्दशाङ्गुलं दशाङ्गुलमतिष्ठदतिष्ठद्दशाङ्गुलम् दशाङ्गुलमिति दशा अङ्गुलम्. ॐ